वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां स्वागतं व्याहरामि। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। अद्य भवतां कृते परमलघु मंजूषायां दशलकारादेश निर्णय इत्याख्ये प्रकरणे अयं द्वितीयः पाठः भवति। तत्र पाठस्य शीर्षकं वर्तते लडाद्यादेशार्थ निरूपणम् इति। इत्येतदधिकृत्य अध्यापयिष्यामि। अत्र मुख्याः प्रतिपादनीयाः ये अंशाः वर्तन्ते, पाठ्यांशाः, ते इत्थं सन्ति। वर्तमानकालस्वरूपं, ततः लिट् तिङर्थः कः, लिटि अनुप्रयुज्यमानानां कृभ्वसाम् अर्थनिर्णयः, लुट् लृट् लेट् लोट् लडादेशार्थः कः, लिंगादेशार्थः कः, तत्र प्रवर्तनास्वरूपम् उक्त्वा तत्र मतान्तर निरासश्च इत्येते विषयाः मुख्यतया अत्र प्रतिपादनीयाः। एतान् अधिकृत्य अध्यापयामि, श्रूयताम्। पाठेऽस्मिन् यथाशीर्षकं लडाद्यादेशार्थनिरूपणं करिष्यते। पूर्वस्मिन् पाठे एवकारार्थविचारं समाप्य भवद्भिः यदधीतं तत्र प्रथमं धात्वर्थनिरूपणानन्तरं ततो विधीयमानस्य लकाराणां तदादेशतिबादीनां वा अर्थोऽपि यत्नतः ज्ञातव्यः इति कृत्वा ग्रंथकारेण दशलकारादेश निर्णयाख्यं प्रकरणम् आरब्धम्। तत्र धातोः विधीयमानाः लकाराः वाचकाः उत तिबादी लकारादेशाः इति चिन्ता कृता। तत्र नैयायिकाः लकाराणामेव वाचकत्वं लकाराणां न्यूनसंख्यकत्वात् तत्र शक्तिकल्पनं लाघवाय, आदेशानां च बहुसंख्यकत्वात् तत्तदादेशे शक्तिकल्पनं शक्तीनामानन्त्यात् गौरवाय, सूत्रकारस्यापि तत्रार्थे सम्मतिरित्यादिकं वदन्ति। शाब्दिकास्तु अनुभवबलात् आदेशेषु एव व्यवहारदर्शनात् उच्चारित एव शब्दः अर्थप्रत्यायकः नानुच्चारितः इति भाष्यवचनाच्च लादेश तिबादीनामेव तत्तत् प्रयोगे उच्चारितत्वात् तेषामेव वाचकत्वम् इति स्वीकुर्वन्ति। वस्तुतस्तु लकाराणां वाचकत्वं द्योतकत्वम् उभयमपि भाष्यसम्मतं, तथापि तत्र वाचकत्वे नैर्भर्यमस्ति वैयाकरणानां। द्योतकत्वं तु धातावेव विद्यमानाः ये वर्तमानाद्यर्थाः तेषां लकारेण द्योत्यत्वम् आदाय पक्षेऽस्मिन् लडादयः तात्पर्यग्राहकाः। क्रियासामान्यवाचकस्य धातोः वर्तमानादि विशिष्टार्थे लक्षणा च स्वीक्रियते। वाचकत्वं तु अन्वयव्यतिरेकाभ्यां साधयितुं शक्यम्। लडादिसत्वे तत्तदर्थ प्रतीतिः, लडाद्यभावे तु न इति व्यतिरेकः। इत्थं लकाराणां न वाचकत्वं तदादेशानामेव तदिति प्रतिपाद्य लकारसामान्यार्थ विवेचनं कृतमासीत्। तत्र तत्प्रतिपादनाय दीक्षितकारिका च उद्धृता। फलव्यापारयोस्तत्र फले तङ्यक्चिणादयः व्यापारे शप्शनमाद्यास्तु द्योतयन्त्याश्रयान्वयम् इति। तेन संख्याविशेष कालविशेष कारकविशेष भावाः लादेशस्य अर्थाः भवन्ति, लादेशमात्रस्य अर्थाः भवन्ति इति निरूपितं। लडादेशस्य वर्तमानकालः शबादि समभिव्याहारे कर्ता, यक्षिण समभिव्याहारे भावकर्मणि, उभय समभिव्याहारे एकत्वादि संख्या च अर्थः इति। एवञ्च तिङर्थः कर्ता व्यापारे, कर्म च फले विशेषणं भवति। यथोक्तं दीक्षितेन फलव्यापारयोर्धातुः आश्रयेतु तिङः स्मृताः, फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति। इत्यनया कारिकया फलव्यापारौ धात्वर्थः इति प्रतिपाद्यते। तथैव तिङर्थः कर्ता व्यापारे, कर्म च फले विशेषणम् इति मुख्यांशस्य प्रकृते बोधनाय कारिकेयम् उद्धृता ग्रन्थकारेण। ततः क्रियाप्रधानमाख्यातमिति यास्कोक्तौ क्रियापदं करणव्युत्पत्त्या व्यापारपरं, कर्मव्युत्पत्त्या तु फलपरं, तेन कर्तृप्रत्ययस्थले फलविशिष्ट व्यापार विशेषकः
कर्म प्रत्यय स्थले व्यापार विशिष्ट फल विशेषकः शाब्दबोधः इति फलति तथा च ग्रामं गच्छति चैत्रः इत्यत्र एकत्वावच्छिन्न चैत्राभिन्न कर्तृको वर्तमानकालिको ग्रामाभिन्न कर्मनिष्ठो यः संयोगः तदनुकूलो व्यापारः इति बोधः भवति। ग्रामो गम्यते मैत्रेण इत्यत्र तु मैत्रकर्तृक व्यापारजन्य एकत्वावच्छिन्न ग्रामाभिन्न कर्मनिष्ठ संयोगः इति च बोधो भवति इति लकारादेश सामान्यार्थः प्रतिपादितः आसीत्। अस्मिन् पाठे तत्तल्लकारादेशस्य विशेषार्थः विचार्यते। विशेषज्ञानं प्रति सामान्यज्ञानस्य कारणत्वात् पूर्वतनपाठे प्रतिपादितस्य सामान्यर्थस्य स्मरणं कारितम्। एवञ्च अस्मिन् पाठे मुख्यांशाः भवन्ति वर्तमानकालस्वरूपं लीडादितिङामर्थविशेषनिरूपणं लिङ्गर्थश्च इति। तत्र लिङ्गर्थे प्रवर्तनास्वरूपं प्रवर्तनायाञ्च पुनः तत्र मतमतान्तराणि इत्यादिकम्। आदौ वर्तमानकालस्वरूपं किमिति पश्यामः। तत्र वर्तमाने लट् इति सूत्रेण वर्तमान क्रियावृत्तेर्धातोः लट् विधीयते इत्यर्थः वर्णितः। तस्य स्थाने ये तिबादयश्च विधीयन्ते ते तत्तत् पुरुषवचन विवक्षायां लटः आदेशत्वेन जायमानाः वर्तमान क्रियायाः वाचकाः इति। तत्र किं नाम वर्तमानत्वम् इति चेत् जिज्ञासायां तत्र ग्रन्थकारः तल्लक्षणं कथयति। प्रारब्धापरिसमाप्तक्रियोपलक्षितत्वं वर्तमानत्वम् इति। प्रारब्धापरिसमाप्तक्रियोपलक्षितत्वं। प्रारब्धा नाम भूतकाले उपक्रांता किन्तु अपरिसमाप्ता नाम अपूर्णा या क्रिया तस्याः उपलक्षितत्वं नाम आश्रयत्वं हि वर्तमानत्वं। यथा एकत्र समन्वयं कुर्मः। पाकक्रिया नाम चुल्युपरि धारण प्रभृति चुल्यधः स्थापनपर्यन्तं प्रवर्तते। चुल्युपरि धारणेन प्रारभ्यते चुल्यधस्थापनेन च समाप्यते। तथा च तदंतराल समये या क्रिया सा प्रारब्धा परिसमाप्ता क्रिया। तदाश्रयः कालः यो अंतराल कालः नाम मध्ये वर्तमानः सः वर्तमान कालः इत्युच्यते। एवञ्च तदानीं पचति इति लट्लकारः प्रयुज्यते। अत्र प्रसंगोपात्ता काचित् शंका मनसि उदेति। यद्यपि मूले इयं शंका नोत्थापिता तथापि भवतां ज्ञानाय सर्वत्र उपयोगाय च भवति प्रसिद्धा इयं शंका। अतः शंकाम् उत्थाप्य तस्याः समाधानं च किमुक्तं ग्रन्थान्तरेषु इति विवृणोमि। पूर्वोक्तरीत्या या क्रिया प्रारब्धा परिसमाप्ता तदाश्रय कालस्य वर्तमानत्वे तादृशस्य कालस्य वाचकतया यदि लटः प्रयोगः तदा आत्मास्ति पर्वताः सन्ति इति प्रयोगः नोपपद्यते। यतः तत्रैव लट् प्रयोगः यत्र क्रियायाः प्रारब्धा परिसमाप्तत्वे वर्तमानकालः इति। तथा सति प्रकृते आत्मधारणानुकूल क्रियायाः नित्यत्वात् सदा वर्तमानत्वात् प्रारंभ एव नास्ति। प्रारब्धा परिसमाप्तत्व रूप वर्तमानत्वस्य तत्क्रियायाः अभावात् कथं तत्र लट् प्रयोगः इति एकः प्रश्नः। एवमेव पर्वताः सन्ति इत्यादौ पर्वतकर्तृकसत्तायाः अपि अनादित्वात् सत्तानुकूल क्रियायाः आरम्भस्यैव अभावे प्रारब्धा परिसमाप्तत्व रूपस्य वर्तमानत्वस्य सत्तायाम् अभावात् कथं सन्ति इति प्रयोगः नाम लट् प्रयोगः इति अपरः प्रश्नः। अस्याञ्च अवस्थायां किम् एतादृश प्रयोगाणाम् असाधुता उत वर्तमानत्वलक्षणमेव अयुक्तम् इति चेत् अत्र समाधानमित्थमस्ति। तत्र भूषणसारे कौण्डभट्टेन विशिष्य इयं शंका तत्र समाहिता। तत्र भूषणसारे कौण्डभट्टः कथयति यद्यपि आत्मकर्तृक धारणानुकूल व्यापारस्य पर्वतकर्तृक सत्तानुकूल व्यापारस्य च नित्यत्वात् प्रारब्धा परिसमाप्तत्व रूपं वर्तमानत्वं तत्र वक्तुमशक्यं तथापि लट् प्रयोगस्तु उपपादयितुं शक्य एव। तथा हि यस्मिन् काले आत्मा अस्ति इति प्रयोगः क्रियते यस्मिन् काले पर्वताः सन्ति इति प्रयोगश्च क्रियते तदा तत्तत्कालिकराज्ञां या क्रिया प्रारब्धा परिसमाप्ता तत्क्रियागतं वर्तमानत्वं पर्वतकर्तृकसत्तायाम् आरोप्य पर्वताः सन्ति इति प्रयोगः उपपाद्यते। एवमेव आत्मा अस्ति इति प्रयोगेपि शरीर विशिष्टः आत्मा आत्मशब्दवाच्यः इति स्वीकृत्य शरीरस्य या क्रिया प्रारब्धा परिसमाप्ता तदीय क्रियागतं वर्तमानत्वम् आत्मनि आरोप्य आत्मा अस्ति इति व्यवहारश्च उपपाद्यते।
अत्रार्थे वाक्यपदीय प्रमाणमप्यस्ति तत्र हि वाक्यपदीय इत्थमुक्तं परतो भिद्यते सर्वमात्मा तु न विकम्पते आत्मा तु न विकल्पते इत्यपि पाठः तत्र वर्तते। पर्वतादि स्थितिस्तस्मात् पररूपेण भिद्यते इति अस्याः कारिकायाः भावस्तु एवं वर्तते। सर्वं नाम नित्यम् अनित्यं सर्वमपि पदार्थजातं परतः नाम पदार्थान्तरगत क्रियावेशतः भिद्यते भूत भविष्यदादि भिन्न व्यवहार विषयो भवति। आत्मा तु नाम द्रव्यं तु न विकम्पते न विचलति स्वतः क्रियाश्रयो न भवति इति। तस्मात् नाम स्वरूपेण सर्वस्याप्यर्थस्य भेदा संभवात् पर्वतादि स्थितिः आदिना घटादेः अनित्यस्य संग्रहः तेषां स्थित्यादिः पररूपेण नाम राजदेवदत्तादिनिष्ठ क्रियारूपेण भिद्यते भूत भविष्यदादि भिन्न व्यवहार विषयो भवति इति। एवञ्च अस्याः कारिकातः स्पष्टं ज्ञायते यत् आत्मा अस्ति पर्वताः सन्ति इत्यादौ आत्मसत्तायाः पर्वतकर्तृकस्थितेश्च नित्यत्वेन सनातनत्वात् स्वतः वर्तमानत्वादिभेदस्योपपादयितुम् अशक्यत्वेपि पदार्थान्तरगतक्रियातः वर्तमानत्वादिकम् उपपादयितुं शक्यत एव। इयं प्रसंगोपात्ता शंका मूले अनुक्तापि भवतां ज्ञानवर्धनाय उत्थाप्य समाहिता तेन केनचिदेवं यदि शङ्क्यते तर्हि भवद्भिः समाधातुं तत्र शक्यते। अयञ्च विचारः व्याकरणशास्त्रे प्रसिद्धः एव। इत्येतावता लड्विषयकः विचारः समाप्तः। नाम लडादेशविषयकः। लिट् तिङ्गर्थस्य कः अर्थः इति अधुना लिट् तिङ्गर्थः कः इति अधुना विचार्यते। लिट् तिङ्गस्तु भूत अनद्यतनकालः परोक्षत्वञ्च अधिकः अर्थः शेषं लड्वत्। शेषम् इत्युक्ते संख्याकारकादियोगः लडिव भवति इत्यर्थः इति मूले उक्तम्। परोक्षत्वञ्च कारके विशेषणं न तु क्रियायां तस्याः अतीन्द्रियत्वेन लिट् सूत्रे भाष्ये प्रतिपादनात् व्यभिचाराभावात् इति। एतावता मूलं यदुक्तं तस्य कः आशयः इति निरूपयामि। परोक्षे लिट् इति सूत्रेण लिट् विधीयते। अत्र सूत्रे भूते इति सूत्रम् अधिक्रियते। अनद्यतने लङ् इत्यस्मात् सूत्रात् अनद्यतने इति पदं च अत्र अनुवर्तते। एवञ्च अनद्यतन भूते विद्यमानाया परोक्षा क्रिया तद्वाचकात् धातोः लिट् स्यात् इति फलितार्थः। अनद्यतन इत्युक्तत्वात् अद्यतनमपि कालभेदः तेन लक्ष्यते। तथा हि कालः द्विविधः अद्यतनः अनद्यतनश्च इति। अतीतायाः रात्रेः पश्चार्धेन आगामिन्याः रात्रेः पूर्वार्धेन च सहितः दिवसः अद्यतनः तद्भिन्नः अनद्यतनः। एवं परोक्षत्वं नाम इन्द्रियागोचरत्वम् इन्द्रिय अगोचरत्वम् इति। इदञ्च परोक्षत्वं कारके विशेषणं न तु क्रियायां तस्याः अतीन्द्रियत्वात्। किञ्च क्रियायां कदापि परोक्षत्वाभावः नास्ति इति ग्रन्थकारः कथयति। तत्र भाष्ये तथा उक्तत्वात् इत्यादिकं यदुक्तं तत् किमुक्तं भाष्ये इति पश्यामः। क्रिया नाम तत्र भाष्ये किमुक्तं क्रिया नाम इयम् अत्यन्तापरदृष्टा पूर्वापरीभूता न शक्या पिण्डीभूता निदर्शयितुम् इति। पूर्वापरीभूतावयवसमूहरूपा क्रिया इयम् अत्यन्तम् अपरदृष्टा नाम परेण प्रत्यक्षेण दृष्टा न इन्द्रियगोचरा न भवति इति यावत्। तस्मात् भाष्याच्च स्पष्टमेव लभ्यते यत् क्रियायाः सर्वदा इन्द्रियगोचरत्वं नास्ति इति। एवञ्च प्रत्यक्षरूपक्रियायाः एव अभावात् व्यावर्त्या प्रसिद्ध्या परोक्षाया क्रिया इति क्रियायां परोक्षत्वविशेषणं व्यर्थमेव। यतो हि विशेषणं तत्रैव अर्थवान् भवति यत्र संभव व्यभिचाराभ्यां स्याद्विशेषणमर्थवत् इति तत्र उक्तिः वर्तते। नाम यत्र संभवश्च वर्तते व्यभिचारश्च वर्तते तत्रैव विशेषणमपि युज्यते। अत्र तु व्यभिचाराभावात् तत्र विशेषणस्य अपेक्षा एव नास्ति। तस्मात् क्रियायां परोक्षत्वविशेषणं न भवति इति ग्रन्थकृदाशयः। एतद् भाष्यात् परोक्षत्वं क्रियायाः विशेषणं न भवति इति प्रतिपादितेपि दीक्षितादयः वैयाकरणास्तु परोक्षत्वमपि क्रियाविशेषणम् इति वदन्ति। तेषाम् अयम् अभिप्रायः क्रियायाः अवयवसमूहरूपत्वात् अवयवानाम् आशुतरविनाशित्वाच्च तत्समूहरूपायाः क्रियायाः इन्द्रियगोचरत्वाभावेपि अवयवानाम् इन्द्रियगोचरत्वं तु अनुभवसिद्धमेव।
तथा च परोक्षा या क्रिया तद्वाचकात् धातोः लिट् इति वाक्यस्य क्रियायाः अवयवानां परोक्षत्वे लिट् अवयवानाम् अपरोक्षत्वे तु नैव लिट् इति प्रयोक्तव्यः, नैव लिट् प्रयोक्तव्यः इति अवयव परोक्षत्वापरोक्षत्वे आदाय व्यावर्त्यं संपाद्य परोक्ष पदमपि क्रियायां विशेषणतया अन्वेति इति कथयन्ति। अवश्यम् अवयवानाम् इंद्रिय गोचरत्वं तु अभ्युपेयमेव, अन्यथा पश्यमृगो धावति इति प्रयोगो न स्यात्। तत्प्रयोगो हि धावन क्रियायाः दर्शन विषयत्वम् अभिप्रेत्यैव लोके प्रसिद्धः। यदि अवयव रूप क्रियायाः अपि इंद्रिय गोचरत्वं न स्यात् तर्हि धावन क्रियायाः दर्शन कर्मत्व अप्रसिद्ध्या तदभिप्रायेण प्रयुक्तं पश्यमृगो धावति इति वाक्यमेव असंगतं स्यात्। अयं दीक्षित कोण्डभट्ट मतानुवादः ग्रन्थे अनुक्तः प्रसंगोपात्तः एव भवतां ज्ञानाय उपस्थापितः, यतः दीक्षितादिभिः परोक्षत्वमपि क्रियाविशेषणमिति प्रतिपादितं। वस्तुतः तत्पूर्वपक्षत्वेन मनसि कृत्य ग्रन्थकारस्य परोक्षत्वं न क्रियाविशेषणमिति प्रतिपादने बीजमन्वेष्टव्यं, तथा च अस्यापि अपेक्षा आसीत्, तस्मादुक्तं भवतां कृते। एतावता लिट् तिङ्गः कः अर्थः इति निरूपितम्। अधुना लिटि अनुप्रयुज्यमानानां क्रभ्वसाम् अर्थनिर्णयः क्रियते। लिटि अनुप्रयुज्यमानानां कृ भू अस धातूनां कः अर्थः इति सम्प्रति विचार्यते। तथा हि लिटि अनुप्रयोगस्थले कास् प्रत्ययादाममन्त्रे लिटि इजादेश्च गुरुमुतो नृच्छः दयायासश्च उषविद जागृभ्योऽन्यतरस्याम् इत्यादि सूत्रैः आम् विधीयते। आमः परस्य लिटः आमः इति सूत्रेण लुक् क्रियते। ततः कृ भू अस् धातुषु अन्यतमस्य तत्र अनुप्रयोगः क्रियते। एतादृशस्थले क्रभ्वसां सामान्य व्यापारो नाम क्रियासामान्यमेव अर्थः। तत्तत् क्रियाविशेषस्तु आम् प्रकृतेः धातोरेव, नाम आम् प्रकृतिः, आमः प्रकृतिः या तस्मात् धातोः इत्यर्थः। तत्र सामान्य विशेषयोः अभेदान्वयः, यतोहि क्रियासामान्यमर्थः क्रभ्वसां, विशेषार्थस्तु धातोरेव आम् प्रकृतेः। एवञ्च सामान्य विशेषयोः अभेदान्वयः अकर्मक प्रकृतिक आमन्त प्रयुक्त क्रभ्वसाम् अकर्मिकैव क्रिया, वस्तुतस्तु अनुप्रयुक्तानां क्रभ्वसां फलशून्य क्रियावाचकत्वमेव सकर्मक अकर्मक इत्यादि व्यवहारस्तु आम् प्रकृतिभूत धातोरेव। एवञ्च एधाञ्चक्रे चैत्रः इत्यत्र एकत्वावच्छिन्न परोक्षत्वावच्छिन्न चैत्रकर्तृका भूतानद्यतन काल अधिकरणिका वृद्ध्यभिन्ना क्रिया इति बोधः भवति। परोक्षे लिट् इति सूत्रार्थवर्णन वेलायाम् अनद्यतन भूते विद्यमानाया परोक्षा क्रिया तद्वाचकात् धातोः लिट् स्यादित्यर्थः खलु उक्तः आसीत्। तत्र किं नाम परोक्षत्वम् इति चेत् साक्षात् कृतमित्येतादृश विषयताशालिज्ञाना विषयत्वं परोक्षत्वम्। एवमेव भूतानद्यतनत्वं च अद्यतन अष्टप्रहरि व्यतिरिक्तत्वे सति भूतत्वं भूतानद्यतनत्वम् इति अर्थस्तु स्पष्ट एव। इत्येतावता लिट् तिङर्थः विवृतः। अधुना नेक्स्ट लुट् लिट् लेट् लोट् लङ्गादेशार्थाः के इति प्रतिपाद्यते। तत्र लुडादेशस्य तु भविष्यत् अनद्यतनार्थो अधिकः, शेषं पुरुषवचनाद्युपपत्तिस्तावत् लड्वदेव अत्रापि वक्तव्या। भविष्यत्वञ्च वर्तमान प्रागभाव प्रतियोगिक क्रियोपलक्षितत्वम्। यस्याः वर्तमाने प्रागभावः तस्याः क्रियायाः उपलक्षितत्वं हि भविष्यत्वम् इति सुलभः अर्थः। नाम यत्र वर्तमाने प्रागभावः तस्याः क्रियायाः उपलक्षितत्वं नाम आश्रयत्वं भविष्यत्वम् इति। लृट् तिङस्तु भविष्यत् सामान्यमर्थः। भविष्यत् सामान्यं नाम सामान्य भविष्यत् कालः अद्यतन अनद्यतन निर्विशेषः इति। लेट् तिङस्तु विद्यादिरर्थः छन्दसि प्रतिपाद्यते लिङर्थे लेट् इति सूत्रात्। लट् क्रियातः लेडो डाटौ इति विशेषः अत्र भवति, भवति भवाति इति प्रयोगदर्शनात्। लटि शबादि विकरण प्रत्ययाः उक्ताः। लेटि तु छान्दसत्वात् अडागमः, आडागमश्च
मध्ये इति विशेषः। तस्मात् भवति भवाति इति रूपद्वयं भवति। लोट् तिङस्तु विद्यादिरर्थः, तत्र अधीष्टं सत्कारपूर्वको व्यापारः। आगच्छतु भवान् जलं गृह्णातु इत्यादौ अधीष्ट सत्कारपूर्वक व्यापारः। संप्रश्नो नाम अनुमतिः। गच्छति चेत् भवान् गच्छतु इत्यादौ वर्तते। अर्थस्तु सर्वस्यापि स्पष्ट एव, अधिक वक्तव्यस्य अपेक्षा नास्ति। लङ्गादेशस्य तु भूत अनद्यतनत्वम् अधिकः अर्थः, शेषं लड्वत् इति। इत्येतावता लङ्गादेशाः के नाम लिटः आरभ्य लङ् पर्यन्तम् अर्थनिरूपणं कृतम्। अधुना लिङ्गादेशार्थः कः इति विचार्यते। अत्र कश्चन विचारः कृतः वर्तते ग्रन्थे। लिङ्गादेशस्य तु विद्यातिरर्थः। तत्र विद्यादिचतुष्टयस्य अनुस्यूतप्रवर्तनात्वेन चतुर्णां वाच्यता लाघवात् इति कथयति ग्रन्थकारः। कोऽयमर्थः इत्युक्ते विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् इति सूत्रेण विद्यादिषु अर्थेषु लिङ् विधीयते। विद्यादिषु सर्वत्र प्रवर्तनात्वमस्ति। तत्र विद्यादीनां क्रमेण अर्थस्तु इत्थं वर्तते। विधिः नाम प्रेरणं भृत्यादेः निकृष्टस्य प्रवर्तनञ्च प्रवृत्त्यनुकूलो व्यापारः। अर्थात् यद्विषयकत्वेन ज्ञानस्य प्रवृत्तिजनकत्वं सैव प्रवर्तना। सा यदि वक्त्रपेक्षया अपकृष्टोद्देश्यक प्रवर्तक ज्ञान विषयी भूता तदा प्रेरणा भवति। अन्यादृक्तु निमन्त्रणादि व्यपदेश्या इति। एवञ्च अप्रवृत्त प्रयोज्यस्य तदभिलषित अज्ञातोपाय प्रवर्तनम् उपदेशः। यथा स्वर्गकामो यजेत इत्यादिः। आदिनात्र लौकिकत्वं त्वं वस्त्राणि क्षालयेः इत्यादीनां ग्रहणं। प्रकृत उदाहरणे स्वर्गः अभिलषितः। अत्र अप्रवृत्तस्य प्रयोज्यस्य देवदत्तादेः यदभिलषितं स्वर्गः तत्प्राप्तिविषये यः अज्ञातः उपायः यागः तादृशे स्वर्गप्राप्त्युपायभूते यागे प्रवर्तनं देवदत्तादेः अनेन वाक्येन क्रियते इति अयं विधिः इति उच्यते। एवं तर्हि विधिप्रेरणयोः समानार्थकत्वम् आयातं खलु इति चेत् उच्यते स्वसमानोत्तमयोः प्रवर्तनायाम् अतिव्याप्तिवारणाय अत्र निकृष्टत्वोक्तिः। यतोहि विधिः नाम प्रेरणं भृत्यादेः निकृष्टस्य प्रयोजनम् इत्युक्तम् आसीत् खलु। तत्र निकृष्टत्वोक्तिः स्वसमानोत्तयोः प्रवर्तनायाम् अतिव्याप्तिवारणाय। एवञ्च नात्र विधित्वम् इति अर्थतः लाभः। आज्ञाप्यत्वेन निकृष्टत्वं विवक्षितम् इति सूचयितुमेव भृत्यादेः इत्युक्तिः। तेन स्वापेक्षया अधिकवयस्कभृत्यप्रेरणायाः विधित्वमेव भवति। विधिः नाम प्रेरणमिति निरूपितम्। अधुना विधिः निमन्त्रण इति। निमन्त्रण शब्दे प्रवर्तनायाः किं स्वरूपं, यतोहि सर्वत्र प्रवर्तनात्वम् अनुस्यूतरूपेण वर्तते इति उक्तं। तस्मात् निमन्त्रण शब्दे प्रवर्तनायाः स्वरूपं निमन्त्रणं नाम नियोगकरणम्। आवश्यके श्राद्धभोजनादौ स्वाभिलषिते दौहित्रादेः प्रवर्तनं यथा विप्रं निमन्त्रयते इत्युदाहरणे विप्राश्रयक प्रवृत्तिजनक भावनाबोधेन प्रकृते विनियोग पदार्थः नाम प्रवृत्तिः तत्करणं तदनुकूलो व्यापारः इत्यर्थः। एवञ्च अत्रापि प्रवर्तना वर्तते इति आयातम्। एवमेव आमन्त्रणं नाम कामचारानुज्ञा। विधि निमन्त्रण आमन्त्रण इति तृतीयस्य अर्थः उच्यते। आमन्त्रणं हि कामचार अनुज्ञा। सा च स्वाभिलषिते कामचारेण प्रवृत्तस्य निज इष्टसाधनता बोधनम् इति यावत्। तदैव वर्णयति दर्पणकारः। नाम भूषणसारस्य व्याख्या दर्पण इति। तत्र दर्पणकारेण किमुक्तं, स्वेच्छया प्रवृत्तस्य इतरत्र प्रवृत्ति प्रतिबन्धक फल स्वाभिलषित विषयक प्रवृत्त्यनुकूलो व्यापारः। नाम स्वेच्छया प्रवृत्तस्य इतरत्र प्रवृत्ति प्रतिबंधक फलक स्वाभिलषित विषयक प्रवृत्त्यनुकूलो व्यापारः कामचारानुज्ञा। यथा इहासीत आरब्धं कुरुत तत्कुरुष्व यथा हितम् इत्यादौ उपवेशनादि व्यापारे इष्टसाधनता ज्ञानात् प्रवृत्तौ इतरत्र अप्राप्ति अर्थतः फलति। अधीष्टं तु सत्कारपूर्वकः व्यापारः इति तत्रैव नाम लोड् विषये उक्तमासीत्। उदाहरणं पुत्रमध्यापयेत् भवान् इत्यादौ अध्यापनादि व्यापारे सम्मानपूर्वक प्रवृत्त्यनुकूलो व्यापारः अधीष्टपदार्थः। इत्थं विधि निमन्त्रण आमन्त्रण इति चतुर्षु
उपवर्णितेषु चतुर्ष्वपि विद्यादिषु प्रवर्तनात्वम् अनुगतम् अनुस्यूतरूपेण वर्तमानत्वम् इति कृत्वा तच्च एकरूपत्वेन स्वीकारे शक्यतावच्छेदक सामान्य धर्म उपादाय तस्यैव वाच्यत्वात् लाघवमपि भवति अनुरोधेन विद्यादि विशेष उपादानं गौरवाय भवति खलु इति मनसि निधाय ग्रन्थकारः लिखति। नाम अस्य कः अभिप्रायः इत्युक्ते विद्यादिषु चतुर्ष्वपि यदि प्रवर्तना वर्तते तर्हि प्रवर्तनायां लिङ् इत्येव सुवचम् इति कौमुद्यामपि भट्टोजी दीक्षितैः आशयः उक्तः। तत् क्रमेण कथयामि। अधुना एतत् चतुष्टयस्य अनुस्यूत प्रवर्तनात्वेन वाच्यता लाघवात् तत्रार्थे वाक्यपदीयकारसम्मतिरपि वर्तते। तत्र वाक्यपदीये उक्तम् अस्ति प्रवर्तनारूपमनुस्यूतं चतुष्वपि तत्रैव लिङ्गविदातव्यः किं भेदस्य विवक्षया विद्यादिषु चतुर्ष्वपि प्रवर्तना वर्तते एव अयमाशयः। अतः शक्यतावच्छेदक सामान्य ग्रहणात् विधिनिमन्त्रणा इत्यादि सूत्रापेक्षया प्रवर्तनायां लिङ् इत्येव सुवचम् प्रवर्तनात्वं तत्र शक्यतावच्छेदकं भवतु। अयमेव आशयः कौमुद्यां भट्टोजी दीक्षितैरपि उपवर्णितः। एवं तर्हि कथं पाणिनिना चतुर्णामपि पृथगुपादानं कृतम् इत्याशङ्क्य हरिकारिकान्तरम् अवतरति ग्रन्थकारः। न्याय उत्पादनार्थं वा प्रपञ्चार्थमथापि वा विद्यादीनाम् उपादानं चतुर्नामादितः कृतम् इति अनया चतुर्नामपि पृथगुपादानं स्पष्टप्रतिपत्तये प्रपञ्चितम् इत्यायातम्। अधुना सर्वत्रापि प्रवर्तना वर्तते इति खलु उच्यते। प्रवर्तनाया स्वरूपं किम् इति विचारः अधुना प्रस्तूयते। एवञ्च प्रवर्तनारूपं यत् चतुर्ष्वपि सामान्येन अनुगतं किं तत्स्वरूपम् इति चेत् अत्र उच्यते प्रवृत्तिजनकज्ञानविषयतावच्छेदकत्वं प्रवर्तनात्वं तच्च इष्टसाधनत्वस्य अस्ति इति तदेव लिङ्गर्थः। प्रवृत्तिजनकज्ञानविषयतावच्छेदकत्वं किम् इत्युक्ते प्रवृत्तिजनकं यज्ञानम् इदं मदिष्टसाधनमिति ज्ञानम् इष्टसाधनता ज्ञानमेव सर्वत्र प्रवृत्तिजनकं भवति इति ज्ञायते एव भवद्भिः। अन्यथा प्रवृत्तिविषय धर्मिकस्य इष्टसाधनत्व प्रकारकस्य ज्ञानस्य अभावे प्रेरणारूपे व्यापारे सत्यपि प्रवृत्तिर्नैव जायते। अतः प्रवृत्तिजनकं ज्ञानम् इष्टसाधनता ज्ञानम् इदं मदिष्टसाधनम् इत्यादि प्रकारकं तद्विषयः इष्टसाधनं विषयतावच्छेदकम् इष्टसाधनत्वं तदैव प्रवर्तनाशब्देन ग्राह्यमिति वैयाकरणमतम्। एवञ्च विषयतावच्छेदकत्व रूपं प्रवर्तनात्वम् इष्टसाधनत्वे अस्ति इति तदेव प्रवर्तनात्वावच्छिन्नरूपः लिङ्गवाच्यः अर्थः इति ग्रन्थकारस्य अभिप्रायः। एतावता प्रवर्तनात्वं नाम प्रवृत्तिजनकज्ञानविषयतावच्छेदकत्वम् इति यदुक्तं तच्च इष्टसाधनत्वस्य वर्तते तदेव लिङ्गर्थः इति वैयाकरणैः प्रतिपादितं च तत्रैव विषये केचन विप्रतिपद्यन्ते शास्त्रकाराः। यथा इष्टसाधनत्वे एतादृशं प्रवर्तनात्वं वर्तते तथा कृतिसाध्यत्वेपि वर्तते। नाम यया रीत्या इष्टसाधनत्वे प्रवर्तनात्वं प्रतिपाद्यते तयैव रीत्या कृतिसाध्यत्वेपि तद्वर्तते खलु। तस्मात् कृतिसाध्यत्वमपि विद्यर्थः नाम लिङ्गर्थः इति स्वीक्रियताम् इति ते वदन्ति। अन्यथा इष्टसाधनता बुद्धिमात्रस्य प्रवृत्तिजनकत्व स्वीकारे चन्द्रगमनं मदिष्टसाधनम् इति चन्द्रमण्डलग्रहणादौ तादृश इष्टसाधनता बुद्धौ सत्यामपि चन्द्रगमने प्रवृत्ति न जायते इति कार्यकारणभावस्य व्यभिचारः स्यात्। यतोहि चन्द्रगमनम् अदिष्टसाधनमिति मात्रमुक्तौ तावता सः तत्र गन्तुं तु न प्रभवति इति कृतिसाध्यत्वं नास्ति। अतः इदं मदिष्टसाधनम् इदं मत्कृतिसाध्यम् इति कृतिसाध्यत्वस्यापि तत्र सत्वमुपेक्षितम्। अतः तन्मात्रस्य न प्रवृत्तिजनकविषयतावच्छेदकत्वरूपं प्रवर्तनात्वम् अपि तु कृतिसाध्यत्वस्यापि इत्यपि तत्र योजनीयम्। एवञ्च कृतिसाध्यता ज्ञानस्यापि प्रवृत्तिजनकत्वस्वीकारे तु चन्द्रगमने इष्टसाधनता बुद्धौ सत्यामपि कृतिसाध्यता ज्ञानं नास्ति। अतः तदभावात् तत्र प्रवृत्तिर्वार्यते। एवमेव बलवत् अनिष्टाननुबन्धित्वज्ञानमपि प्रवृत्तिजनकम् इति मन्तव्यम्। तथा च प्रवृत्तिजनकं यज्ञानं बलवदनिष्टाननुबन्धित्वज्ञानं तद्विषयतावच्छेदकं बलवदनिष्टाननुबन्धित्वम् इति विषयतावच्छेदकत्वरूपं प्रवर्तनात्वं तत्रापि अस्ति।
बलवदनिष्टाननुबन्धित्व ज्ञानस्यापि प्रवृत्तिजनकत्व अस्वीकारे विषसंप्रक्त मधुभोजने कर्मणि पुरुषस्य इष्टसाधनता बुद्धिरस्ति कृतिसाध्यता बुद्धिरपि वर्तते इति तत्र प्रवृत्तिः स्यात्। बलवदनिष्टाननुबन्धित्व ज्ञानस्यापि प्रवृत्ति हेतुत्व स्वीकारे तु तत्र विषसंप्रक्त मधुभोजने इदं भोजनं मदनिष्टं मरणं साधयति इति अनिष्टानुबन्धित्व ज्ञानमेव अस्ति न तु अनिष्टाननुबन्धित्व ज्ञानमिति न तादृशे कर्मणि तस्य प्रवृत्तिः। अतः इष्टसाधनत्ववत् कृतिसाध्यत्वस्य बलवद् अनिष्टाननुबन्धित्वस्य च प्रवृत्तिजनकज्ञानविषयतावच्छेदकत्व रूपस्य प्रवर्तनात्वस्य सत्वात् तत्रापि लिङ्गः शक्तिः कल्पनीया इति मतान्तरम्। किन्तु नेदं मतं संगतम्। यतो हि कृतिसाध्यता बुद्धेः भवतु प्रवृत्तिजनकत्वम् एवं कृतिसाध्यत्वस्य भवतु प्रवृत्तिजनकज्ञानविषयतावच्छेदकत्वं तावतापि तस्य न लिङ्गवाच्यत्व सिद्धिः। कुत इति चेत् अनन्यलभ्यः शब्दार्थः इति न्यायेन प्रकारान्तरेण अलभ्य एव अर्थः शब्दस्य शक्योऽर्थो भवति। प्रकृते कृतिसाध्यत्वं तु अनुमान प्रमाण गम्यं भवति। यागो मत्कृतिसाध्यः मत्कृतिसाध्यत्व विरोधि धर्मानाक्रान्तत्वात् चन्द्रगमनं मत्कृत्यसाध्यं मत्कृतिसाध्यत्व विरोधि धर्माक्रान्तत्वात् इति अनुमान प्रमाणेनैव कृतिसाध्यत्व असाध्यत्वे ज्ञातुं शक्ये इति न तयोः लिङ्गाबोध्यत्वम् इति वैयाकरणमतम्। तस्मात् अनन्यलभ्यो हि शब्दार्थः इति कृत्वा कृतिसाध्यत्वस्य अनुमान प्रमाणगम्यत्वात् अस्य प्रवृत्तिजनकज्ञानविषयतावच्छेदकत्वं नास्ति इति प्रतिपाद्यते। एवमेव बलवदनिष्टाननुबन्धित्वमपि न लिङ्गर्थः। यतः कार्यमात्रं प्रति प्रतिबन्धकाभावस्य कारणत्वं सर्वतन्त्रसिद्धम्। प्रतिबन्धकसद्भावे कार्यानुदयात् कार्यमात्रं प्रति प्रतिबन्धकाभावः हेतुः एवञ्च विषसंपृक्तमधुभोजने कृते मरणं जायेत अतः भोजनजन्य सुखापेक्षया दुःखमेव अधिकमस्ति इति ज्ञानं तादृशे कर्मणि द्वेषमुत्पाद्य प्रवृत्तिं प्रतिबध्नाति। अतस्तत्र दुःखाधिक्यज्ञानेन यो द्वेषोऽस्ति स एव प्रतिबन्धकः। द्वेषाभावः प्रतिबन्धकाभाव विधया कार्यमात्रं प्रति हेतुरिति तस्य न लिङ्गवाच्यत्व स्वीकारः। अतः केवलम् इष्टसाधनत्वमेव लिङ्गर्थः इति वैयाकरणानां मतम्। अनया रीत्या वैयाकरणाः इष्टसाधनत्वमेव लिङ्गर्थः कृतिसाध्यत्वं वा बलवदनिष्टाननुबन्धित्वं वा न लिङ्गर्थः इत्यत्र मण्डनमिश्रोक्तिमुद्धृत्य स्वमतं दृढयन्ति। तथा हि पुंसां नेष्टाभ्युपायत्वात् क्रियास्वन्यप्रवर्तकः प्रवृत्तिहेतुं धर्मञ्च प्रवर्तनाम् इति मण्डनमिश्रेण उक्तम्। इष्टाभ्युपायत्वं नाम इष्टसाधनत्वं तस्मादन्यः नाम बलवदनिष्टाजनकत्वादिः पुंसां यागादिक्रियासु प्रवर्तकः न नाम प्रवृत्तिजनकज्ञानविषयो न भवति अपितु इष्टसाधनत्वमेव। यतः प्रवृत्तिहेतुं धर्मं नाम प्रवृत्तिजनकज्ञानविषयतावच्छेदकं धर्मं प्रवर्तनाशब्देन वदन्ति व्यवहरन्ति इति। इति एतत् सर्वं भूषणादिग्रन्थेषु विस्तरेण निरूपितमेव। ग्रन्थकारोऽपि इदमेव अनुमन्यते। तस्मात् तेन इदं तु अन्यत्र विस्तरः इत्यादि रीत्या तत्र मूले लिखितम्। एतावता लिङ्गर्थः कः नाम प्रवर्तना। तत्र लिङ्गादेशार्थः पूर्णतया अत्र विवृतः। अनया रीत्या पाठस्य अस्य विषयाः ये मुख्यांशाः अस्माभिः उक्ताः आसन् ते सर्वेपि समाप्ताः। अधुना ये विषयाः विस्तरेण प्रतिपादिताः तेषां बिन्दुरूपेण संग्रहः उच्यते। तत्रादौ वर्तमानकालस्वरूपमुक्तम् अस्माभिः। तच्च प्रारब्धापरिसमाप्तक्रियोपलक्षितत्वं तदनु लिट्टिङ्गर्थः भूत अनद्यतनकालः परोक्षत्वञ्च तत्र परोक्षत्वं न क्रियाविशेषणं ग्रन्थकृन्मते। ततः लिटि अनुप्रयुज्यमानानां कृभ्वसाम् अर्थनिर्णयः कृतः तद्धि क्रियासामान्यमेव। ततः क्रियासामान्यमेव कृभ्वसाम् अर्थः
तत्तद्विशेषार्थस्तु आम प्रकृतिक धातोरेव। तदुक्त्वा लृट् लेट् लोट् लङ्गादेशार्थाः के इत्युक्तम् इति निरूपितं। तत्र लिङ्गादेशार्थः सच विद्यादि इत्यर्थः तत्र वर्णितः। विस्तरेण तत्र शास्त्रकाराणां मतमतान्तरमपि वर्तते इति सर्वम् उपवर्ण्य संग्रह्य प्रवर्तनात्वं नाम प्रवृत्तिजनकज्ञानविषयतावच्छेदकं प्रवर्तनात्वं तच्च इष्टसाधनत्वस्य अस्ति इति तदेव लिङ्गर्थः इति सर्वं निरूपितं। तत्र विद्यादिरर्थः प्रवर्तना सूत्रोक्त नाम विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् इति सूत्रे आद्ये आरभ्य चतुर्षु नाम विधि निमंत्रण आमंत्रण अधिष्ट इत्येतेषु चतुर्षु अनुगततया वर्तते इति कृत्वा विधि निमंत्रणामंत्रण इत्यपेक्षया इति न्यासापेक्षया प्रवर्तनायां लिङ् इत्येव सुवचम् इत्यादि न्यासान्तरकल्पनायां लाघवं प्रदर्श्य सूत्रकृन्यासः प्रपञ्चार्थ एव स्पष्टप्रतिपत्तये एव वर्तते इति वाक्यपदीयोक्तप्रमाणेन पुष्टीकृतम्। अन्ते च प्रवर्तनात्वम् इष्टसाधनत्वमेव वा लिङ्गर्थः इति मतान्तरनिरासपूर्वकं स्वमतम् उपस्थाप्य वैयाकरणसम्मतसिद्धान्तः उपस्थापितः। अनया रीत्या अयं पाठः समाप्तः। शुभमस्तु।